गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः तस्मै श्रीगुरवे नमः इदानीम् परमहंसस्य प्रकोष्ठे भोजनं कर्तुम् इच्छुकः राकालः तत्र बहवः जनाः सन्ति इति विशङ्कमानः अस्ति इदानीं किञ्चित् कालात् परमहंसः स्वस्मिन् यशोदायाः वात्सल्यभावम् आरोप्य राखालं गोपालभावेन पश्यन्नस्ति श्रीरामकृष्णः राखालं त्वं खाद तव लज्जा भवति चेत् एते एकत्र आगत्य तिष्ठन्तु कमपि भक्तं राखालाय किञ्चित् ऐस् स्थापय राखालं वनहुग्लिं त्वं पुनः गच्छसि वा आतपे मा गच्छलः आत भोक्तुम् उपविष्टवान् परमहंसः पुनः इदानीं तेन नटेन सह वदन्नस्ति श्रीरामकृष्णः किमर्थं यूयं सर्वे कालीमन्दिरस्य भोजनप्रसादं न स्वीकृतवन्तः स्व्यकरिष्यथ चेत् सम्यक् अभविष्यत् किल नटः आहारविषये अस्माकं सर्वेषां समानरुचिः नास्ति अतः अस्माकं पाकः पृथक् पृथक् प्रचलति अतिथिशालां गत्वा भोक्तुं सर्वे न इच्छन्ति यदा राखालः भोजनं कुर्वन्नासीत् तदा वरण्डे परमहंसः भक्ताः च सम्भाषणम् अनुवर्तयन्तः सन्ति आत्मसाक्षात्कारप्राप्तिमार्गः श्रीरामकृष्णः नटम् आत्मसाक्षात्कारस्य विषये त्वं पृष्टवान् किल आत्मसाक्षात्कारस्य उपायः व्याकुलता मनुष्येण मनोवाक्कायैः भगवतः साक्षात्कारार्थं प्रयत्नः करणीयः मनुष्ये पित्तरसः अधिकः भवति चेत् तस्य कामलारोगः भवति तदा तेन सर्वं पीतवर्णं दृश्यते युष्मासु नटेषु यः केवलं स्त्री पात्र वहति तस्मिन् स्त्री स्वभाव समागच्छति स्त्री विषयकमेव चिन्तयित्वा चिन्तयित्वा स्त्रियाः सर्वे भावाः विलासाः च तस्मिन् आगच्छन्ति तथा एव भगवतः विषये अस्माभिः अहर्निशं यदि चिन्त्यते तर्हि भगवतः सत्वमेव अस्मासु आगच्छति मनः इत्येतत् रजकगृहस्य वस्त्रवत् तद्वस्त्रं यस्मिन् वर्णे मज्यते सः वर्णः तस्मिन् वस्त्रे समायाति नटः किन्तु आदौ मनः रजकगृहं प्रेषणीयं भवति श्रीरामकृष्णः आम् आदौ चित्तशुद्धिः भवेत् तत्पश्चात् तत् भगवन्तं प्रति परिवर्त्यते चेत् तत् भगवद्वर्णयुतं भवति